अयं निगमशाखिशिखाप्रवालं हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं नः। पर्याप्तम्, एकमेव पर्याप्तम्। इदानीं पूर्वतनपद्ये स्मरन्तु एकवारं। रामः भ्रातृभिः सह उपविष्टवान् अस्ति। पुरतः द्वौ गायकौ रामायणं गातुम् आगत्य उपविष्टौ स्तः। गीतरामायणम् इति श्रुतवन्तो वा भवन्तः? तत्र कुशलव सुनाते गीत स्वयं कः शृणोति इति चेत् रामः स्वस्य चरितं शृणोति न वा? तादृशी स्थितिरस्ति। रामस्य पुत्रौ रामस्य चरितमेव गायतः। पुत्रयोः मुखात् रामः स्वस्य चरितं शृणोति। सः प्रसङ्गः अस्ति इदानीं। कथम् आरम्भं कुरुतः लवकुशौ इति चेत् इदानीं कविः वदति। अस्ति प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुत्सारितदानवानाम् राज्ञामयोध्येति पुरी रघूणाम्। अस्ति प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुत्सारितदानवानां राज्ञाम् अयोध्या इति पुरी रघूणाम्। एका पुरी अस्ति, आसीत् इति न। सामान्यतः वयं यदा कथां वदामः किं वदामः? पूर्वम् एकं नगरम् आसीत्, तत्र एकः राजा आसीत् इति वदामः। सन्दर्भवशात् वदामि, मम पुत्रीमहं प्रतिदिनं कथां श्रावयामि स्म। यदा लघ्वी बालका आसीत्, कथां वदतु इति आरम्भं करोमि। पुरातनकाले एकः ग्रामः आसीत्। सा वदति पुरातनकाले न, आधुनिककाले इति वदतु। श्रुत्वा श्रुत्वा तस्य जामितः भवति। पुरातनकाले इति किमर्थं वदति इति। इदानीं पुरातनकाले अयोध्या इति नगरी आसीत् इति न, इदानीमपि अयोध्या अस्ति। अतः सः वदति अस्ति अयोध्या नाम नगरी। अयोध्या इति एका नगरी अस्ति, एकं नगरम् अस्ति। सा कीदृशी इति चेत् प्रशस्ता, अत्यन्तम् उत्तमा, श्रेष्ठा इत्यर्थः। प्रशस्ता काचित् नगरी, सुन्दरी नगरी। वाल्मीकिरामायणे अयोध्यावर्णनम् इत्येव अस्ति। अयोध्यानगरं कीदृशम् अस्ति तस्य वर्णनमेव विस्तरेण अस्ति। किन्तु अत्र संक्षेपकरणम् उक्तवान् किल, एकेनैव श्लोकेन समापयति। एका प्रशस्ता नगरी अस्ति। अस्ति प्रशस्ता, अयोध्या नाम नगरी अस्ति। कुत्र अस्ति इति चेत् कोसलेषु देशेषु। संस्कृते देशवाचकाः शब्दाः सामान्यतः बहुवचने प्रयुज्यन्ते। एकवचनेपि वक्तुं शक्यते, किन्तु सामान्यतः बहुवचने। कर्णाटकेषु शिराली इति कश्चन ग्रामः अस्ति, तत्र मठः अस्ति इति वयं वदामः। कर्णाटकेषु इति बहवः कर्णाटकदेशाः सन्ति इत्यर्थः न। कर्णाटकेषु बहुवचनप्रयोगः। एवमेव कोसलेषु, कोसलदेशेषु, कोसलेषु अयोध्या नाम नगरी काचिदस्ति। कीदृशाः कोसलाः देशाः इति चेत् जनलोचनानाम् आनन्दसन्दायिनः। आनन्दं वितन्वन्ति, उत्पादयन्ति। केषाम् इति चेत् जनानां नेत्राणाम् आनन्दं जनयन्ति ते कोसलाः देशाः। नेत्राणाम् आनन्दं देशाः जनयन्ति वा इति पृच्छामश्चेत्, कदाचित् रेल्यानेन प्रयाणं कुर्वन्तः गच्छन्तु भवन्तः आभारतं कन्याकुमारीतः दिल्लीपर्यन्तं गच्छन्तु उदाहरणार्थं
मध्ये कदाचित् एतावान् घर्मः भवति, पार्श्वद्वयेपि शुष्काः प्रदेशाः, तदा नेत्रयोः पीडा भवति इव द्रष्टुमपि। तदेव कोङ्कण रैल् मध्ये प्रयाणं कुर्वन्ति चेत् सर्वत्र हरिद्वर्णः दृश्यते, वृक्षाः दृश्यन्ते, लताः दृश्यन्ते, जलं दृश्यते, तदा नेत्रयोः आनन्दः भवति। अतः कोसलदेशे सर्वत्रापि दर्शनेन नेत्राणाम् आनन्दः भवति। अतः कोसलाः देशाः जनलोचनानाम् आनन्दसन्दायिनः। आनन्दसन्दायिनः नाम आनन्दं कल्पयन्ति, तादृशाः देशाः आनन्ददायकाः। जनलोचनानां, जनानां नेत्राणाम् आनन्ददायकाः। कदा आनन्दः भवति नेत्राणाम् इति चेत् समृद्धिः अस्ति चेत्। तत्र समृद्धिरेव नास्ति, दुर्भिक्षः अस्ति चेत् नेत्राणाम् आनन्दः भवति वा? नास्ति। अतः कोऽर्थः इति चेत् समृद्धः देशः कोसलदेशः। तेषु कोसलेषु देशेषु एका नगरी अस्ति। नगर्याः नाम किमिति चेत् अयोध्या इति काचित् नगरी अस्ति। सा अयोध्या नाम नगरी केषां नगरी इति चेत् रघूणां राज्ञां काचित् नगरी। रघवः राजानः। रघुः इति शब्दस्य तस्मिन् कुले सूर्यवंशे जातः एकः राजा अपि रघुः। रघुकुले उत्पन्नाः अपि रघवः। अतः रामोऽपि रघुः एव। अतः रघुराम इत्युच्यते किल, रघुश्चासौ रामश्च, सः रघुरपि सः। अतः रघुशब्दस्य रघुवंशे उद्भूतः इत्यर्थः। केवलं रघुः इत्यपि अर्थः अस्ति, किन्तु रघुशब्दस्य सामान्यतः अर्थः रघुवंशे जातः इत्यर्थः। अतः रघूणां नगरी, रघुवंशे जातानां राज्ञां काचित् नगरी अस्ति। सो प्रशस्ता जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु प्रशस्ता काचित् नगरी अस्ति अयोध्या। केषां नगरी सा इति चेत् राज्ञां, रघूणां राज्ञाम्। अत्र कविः एकं विशेषणं वदति। रघुवंशस्य राजानः कीदृशाः इति चेत् आज्ञासमुत्सारितदानवानां। कदाचित् दानवाः तत्र आगच्छन्ति चेत् दानवानां समुत्सारणं करणीयं। समुत्सारणं दूरे प्रेषणं। दूरे प्रेषणं करणीयं चेत् किं भवति? इदानीं पाकिस्तानदेशीयाः भारतस्य उपरि आक्रमणं कुर्वन्ति चेत् समुत्सारणं करणीयं चेत् किं करणीयं? वयम् आज्ञां कुर्मश्चेत् गच्छन्ति वा? युद्धमेव करणीयं भवति। युद्धं कृत्वा बलप्रयोगं कृत्वा ते बहिः प्रेषणीयाः भवन्ति। किन्तु अत्र कथमस्ति चेत् रघुवंशस्य राजानः एकाम् आज्ञां कुर्वन्ति चेत् ते सर्वे दानवाः परित्यज्य धावन्ति। आज्ञया समुत्सारिताः नाम युद्धस्य आवश्यकतापि नास्ति, केवलम् आज्ञां कुर्वन्ति चेत् पर्याप्तम्। अस्माकं राज्यं परित्यज्य गच्छत इति आज्ञां करोति चेत् भीत्या पलायन्ते। तादृशाः रघुवंशस्य राजानः। आज्ञासमुत्सारितदानवाः रघवः, तेषां रघूणाम्। आज्ञासमुत्सारितदानवानां रघूणाम् अयोध्या इति काचित् नगरी अस्ति इति अन्वयः। अयोध्या तत् किञ्चित् व्युत्पत्तिः अस्ति, इदानीं मास्तु तत्। तत्र गत्वा योद्धुं न शक्यते अन्यैः, अयोध्या इत्यस्ति, भवतु नाम इदानीं। सो अयोध्यायाः राजानः, रघुवंशस्य राजानः आज्ञां कुर्वन्ति चेत् शत्रवः सर्वेपि परित्यज्य भीत्या गच्छन्ति स्म। तादृशानां राज्ञाम् एका राजधानी अस्ति, नगरी अस्ति, तस्याः नाम अयोध्या। तर्हि अन्वयं पुनः एकवारं वदामि। जनलोचनानाम् आनन्दसन्दायिषु कोसलेषु आज्ञासमुत्सारितदानवानां रघूणां राज्ञाम् अयोध्या इति पुरी अस्ति। स्पष्टमभवत्? सर्वे शब्दाः ज्ञाताः? एकवारं। प्रशस्ता
ಶ್ರೇಷ್ಠ ಉತ್ತಮ ಇತ್ಯರ್ಥ. ಪ್ರಶಸ್ತ ಪುರಿ, ಪುರಿ ಇತ್ಯಸ್ಯ ವಿಶೇಷಣಂ. ಅಸ್ತಿ ಪ್ರಶಸ್ತ ಜನಲೋಚನಾನಾಂ ಆನಂದಸಂದಾಯಿಷು ಕೋಸಲೇಷು ಆಜ್ಞಾಸಮುತ್ಸಾರಿತದಾನವಾನಾಂ ರಾಜ್ಞಾಮಯೋಧ್ಯೇತಿ ಪುರಿ ರಘೂಣಾಂ. ಜ್ಞಾತಂ. ತಾಮಾವಸದ್ದಶರಥಃ ಸುರವಂದಿತೇನ ಸಂಕ್ರಂದನೇನ ವಿಹಿತಾಸನ ಸಂವಿಭಾಗಃ ವೃಂದಾರಕಾರಿ ವಿಜಯೇ ಸುರಲೋಕಲಬ್ಧ ಮಂದಾರಮಾಲ್ಯ ಮಧುವಾಸಿತವಾಸಭೂಮಿಃ. दीर्घः एकः शब्दः अस्ति किन्तु अर्थः सरलः अस्ति. ताम् आवसत्, तामावसत् इत्यस्ति किल. ताम् आवसत् दशरथः सुरवन्दितेन संक्रन्दनेन विहितासनसंविभागः वृन्दारकारि विजये सुरलोकलब्धमन्दारमाल्यमधुवासितवासभूमिः. एकः एव शब्दः. ताम् अयोध्यानगरीम् एकः राजा आवसत्, वासं कृतवान्. ताम् नगरीम् आवसत्, वस्तुतः तस्मिन् नगरे अवसत् इति वयं वदामः, किन्तु आवसत् एकव्याकरणसूत्रमस्ति. वसधातोः आङ् उपसर्गः अस्ति चेत् ताम् आवसति इति भवति. चित्रापुरम् आवसति, स्वामिपादाः चित्रापुरम् आवसन्ति. उपसर्गः नास्ति चेत् किं वक्तव्यं? चित्रापुरे वसन्ति. आङ् उपसर्गः अस्ति चेत् वसनिवासे इति धातोः द्वितीया विभक्तिः भवति. अतः तां नगरीं, कां नगरीम्? अयोध्यानगरीं दशरथः अवसत्. आवसत् अर्थः वक्तव्यः, अयोध्यानगरे दशरथः अवसत्. तामावसत् दशरथः. कीदृशः दशरथः? आरम्भे एकं विषयम् उक्तवान्. चम्पूरामायणकारस्य वैशिष्ट्यं नाम बहु संक्षेपं करोति इति. अस्मिन् पद्ये सः किं किं वदति इति चेत्, देवानां राक्षसानां च मध्ये युद्धं प्रवर्तते कदाचित्. तदा साहाय्यार्थं देवाः रघुवंशस्य राज्ञां साहाय्यं याचन्ते. तदा एते राजानः तत्र गत्वा तेषां साहाय्यं कुर्वन्ति. तथा इन्द्रः, देवेन्द्रः दशरथस्य साहाय्यं प्रार्थितवान्. दशरथः गतवान्, युद्धं कृतवान्, दैत्याः सर्वेपि पराजिताः जाताः. तदा दशरथस्य अत्यन्तं सन्तोषः जातः. कियान् सन्तोषः जातः इत्युक्ते, सः स्वस्य सभायां दशरथम् आहूय स्वस्य सिंहासनस्य अर्धभागे तम् उपवेशितवान्. संक्रन्दनेन विहितासन संविभागः. संक्रन्दनः नाम इन्द्रः, देवेन्द्रः. संक्रन्दनेन आसन संविभागः विहितः. स्वस्य आसनमस्ति, आसने एव एकं भागं तस्मै सः कल्पितवान्. इत्युक्ते अन्यत्र उपवेशनं न, अतिशयं दर्शयितुं किं करोति इति चेत् स्वस्य आसने एव उपवेशयति. अतः आसनसंविभागं दत्तवान्. कः? संक्रन्दनः. सो यस्मै एवम् आसनसंविभागः प्रदत्तः आसीत्, संक्रन्दनेन विहितासनसंविभागः, सः दशरथः ताम् अयोध्यानामकनगरीम् आवसत्. एतावत् ज्ञातं वा? तामावसद्दशरथः. कीदृशः दशरथः इति चेत्, सुरवन्दितेन संक्रन्दनेन विहितासनसंविभागः. सः संक्रन्दनः देवः सुरवन्दितः. सर्वे सुराः
ಏತಂ ದೇವೇಂದ್ರಂ ವಂದಂತೆ ಸುರವಂದಿತಃ ಅಯಂ ದೇವೇಂದ್ರಃ ದಶರಥಂ ಆಹೂಯ ಸ್ವಸ್ಯ ಪಾರ್ಶ್ವೇ ಉಪವೇಶಯತಿ ತಾದೃಶಃ ದಶರಥಃ ಸಹ ತತ್ರ ವಾಸಂ ಕೃತವಾನ್ ಅಯೋಧ್ಯಾಯಾಂ. ಏಕದಿನಮತೀತಂ ತತ್ರ ಅಮರಾವತ್ಯಾಂ ಸ್ಥಿತವಾನ್ ಸಹ. ತದಾ ಇಂದ್ರಃ ಸಂತೋಷೇಣ ತಸ್ಮೈ ಮಾಲ್ಯಾರ್ಪಣಂ ಕೃತವಾನ್. ವಯಂ ಕಾರ್ಯಕ್ರಮೇಷು ಕದಾಚಿತ್ ಮಾಲ್ಯಾರ್ಪಣಂ ಕುರ್ಮಃ ಕಿಲ. ಮಾಲಾರ್ಪಣಂ ಮಾಲ್ಯಾರ್ಪಣಂ. ಮಾಲಾ ಇತಿ ಸ್ತ್ರೀಲಿಂಗಶಬ್ದಃ, ಮಾಲ್ಯಂ ಇತಿ ನಪುಂಸಕಲಿಂಗಶಬ್ದಃ. ಸೊ ಮಾಲ್ಯಾರ್ಪಣಂ ಕೃತವಾನ್ ದೇವೇಂದ್ರಃ. ಕೀದೃಶಂ ಮಾಲ್ಯಂ ಇತಿ ಚೇತ್ ಮಂದಾರಮಾಲ್ಯಂ. ದೇವಲೋಕೆ ಮಂದಾರಪುಷ್ಪಾಣಿ ಸಂತಿ. ಪಾರಿಜಾತಪುಷ್ಪಾಣಿ ತಥೈವ ಮಂದಾರಪುಷ್ಪಾಣಿ ಸಂತಿ. ಮಂದಾರಾಣಾಂ ಮಾಲ್ಯಂ ಅರ್ಪಿತವಾನ್. ದಶರಥಃ ಮಂದಾರಮಾಲ್ಯಂ ಧೃತವಾನ್. ಏತಾವತ್ ಸುಂದರಮಸ್ತಿ ಮಂದಾರಮಾಲ್ಯಂ. ತದ್ ಸಹ ನ ನಿಷ್ಕಾಸ್ಯತವಾನ್. ತದ್ ತಥೈವ ಗೃಹೀತ್ವಾ ಸಹ ಭೂಲೋಕಂ ಆಗತವಾನ್. ತದಾ ಕಿಮ್ ಅಭವತ್ ಇತಿ ಚೇತ್ ಮಂದಾರಮಾಲ್ಯಸ್ಯ ಸುಗಂಧೇನ ದಶರಥಸ್ಯ ವಾಸಭೂಮಿಃ ಸರ್ವಾಪಿ ವ್ಯಾಪ್ತಾ ಅಭವತ್. ಕಿಂಚಿತ್ ಸೆಂಟ್ ಧರಾಮಃ ಚೇತ್ ಪ್ರಕೋಷ್ಠಃ ಸರ್ವೋಪಿ ವ್ಯಾಪ್ತಃ ಯಥಾ ಭವತಿ ತಥಾ ಮಂದಾರಮಾಲ್ಯಸ್ಯ ಸುಗಂಧೇನ ದಶರಥಸ್ಯ ವಾಸಭೂಮಿಃ ಸರ್ವಾಪಿ ವ್ಯಾಪ್ತಾ ಅಭವತ್. ತಂ ಸರ್ವಂ ವಂಶಂ ಏಕೇನ ಶಬ್ದೇನ ವದಂತಿ ಪಶ್ಯಂತು. ವೃಂದಾರಕಾರಿ ವಿಜಯೇ ಸುರಲೋಕಲಬ್ಧ ಮಂದಾರಮಾಲ್ಯ ಮಧುವಾಸಿತ ವಾಸಭೂಮಿಃ. ಕದಾ ಮಾಲ್ಯಾರ್ಪಣಂ ಕೃತವಾನ್ ಇತಿ ಚೇತ್ ವೃಂದಾರಕಾರಿ ವಿಜಯೇ. ವೃಂದಾರಕಾಃ ದೇವಾಃ. ದೇವಾನಾಂ ಅರಯಃ ಶತ್ರವಃ ನಾಮ ರಾಕ್ಷಸಾಃ. ಸೊ ವೃಂದಾರಕಾರಯಃ ನಾಮ ರಾಕ್ಷಸಾಃ. ರಾಕ್ಷಸಾನಾಂ ವಿಜಯೇ. ದಶರಥಃ ಯದಾ ಗತ್ವಾ ರಾಕ್ಷಸಾನ್ ಸರ್ವಾನ್ ಜಿತವಾನ್ ಅಸ್ತಿ ತದಾ ತಸ್ಮಿನ್ ಪ್ರಸಂಗೆ ವೃಂದಾರಕಾರಿ ವಿಜಯೇ. ತದಾ ದಶರಥೇನ ಸುರಲೋಕೆ ಲಭ್ಯತೆ. ಕಾ ಲಭ್ಯತೆ? ಮಂದಾರಮಾಲ್ಯಂ. ಸುರಲೋಕಲಬ್ಧ ಮಂದಾರಮಾಲ್ಯಂ. ಸುರಲೋಕೆ ಲಬ್ಧಂ ಮಂದಾರಮಾಲ್ಯಂ ಅಸ್ತಿ. ತಸ್ಯ ಮಂದಾರಮಾಲ್ಯಸ್ಯ ಮಧುನಾ, ಮಧು ಗಂಧಃ, ಮಂದಾರಮಾಲ್ಯಸ್ಯ ಮಧುನಾ ವಾಸಭೂಮಿಃ ಸರ್ವಾಪಿ ಸುಗಂಧಪು ವಾಸಿತಾ ಅಸ್ತಿ. ವಾಸಿತಾ ಅಸ್ತಿ, ಸುಗಂಧಪೂರ್ಣಾ ಜಾತಾ ಅಸ್ತಿ. ತಾದೃಶಃ ದಶರಥಃ. ಯಹ ದೇವಾ ಅಸುರ ಯುದ್ಧ ಮಧ್ಯೆ ರಾಕ್ಷಸಾನ್ ಜಿತವಾನ್, ಯಸ್ಯ ಇಂದ್ರಃ ಸಮ್ಮಾನರೂಪೇಣ ಆಸನೆ ಸಂವಿಭಾಗಂ ದತ್ತವಾನ್, ಯಸ್ಯ ಕಂಠೆ ಮಾಲ್ಯಾರ್ಪಣಂ ಕೃತವಾನ್, ಸಹ ದಶರಥಃ ಮಾಲ್ಯಂ ಸ್ವೀಕೃತ್ಯ ಭೂಲೋಕಂ ಆಗತವಾನ್. ತಸ್ಯ ಸುಗಂಧೇನ, ತಸ್ಯ ಮಧುನಾ, ಮಾಲ್ಯಸ್ಯ ಮಧುನಾ, ಮಧುನಾ ಸುಗಂಧೇನ ಯಸ್ಯ ದಶರಥಸ್ಯ ವಾಸಭೂಮಿಃ ಸರ್ವಾಪಿ ವ್ಯಾಪ್ತಾ ಅಸ್ತಿ ಸೋಯಂ ದಶರಥಃ ತಾಂ ನಗರೀಂ आवसत्. ज्ञातं कोऽपि शब्दः न ज्ञातः भगिनी? प्रश्नः अस्ति? किञ्चित् चिन्तयन्ती अस्ति? प्रश्नः अस्ति? सुरलोकलब्ध मन्दारमाल्यं तेन कुत्र लब्धं? सुरलोके लब्धं. सुरलोकं गतवान् आसीत् किल. सुरलोकं प्रति राक्षसाः आक्रमणं कर्तुम् आगतवन्तः. तत्र युद्धं प्रवृत्तं. राक्षसाः पलायितवन्तः. सुरलोके तस्मै माल्यम् अर्पितवन्तः. कुत्र लब्धम् इति चेत् सुरलोकलब्धं. मन्दारमाल्यं कुत्र लब्धं? सुरलोकलब्धं मन्दारमाल्यम् अस्ति. मन्दारमाल्यस्य मधु बहिरागच्छति. मधुना वासभूमिः सर्वापि वासिता अस्ति, सुगन्धपूर्णा जाता अस्ति. सोऽयं दशरथः तत्र वासं कृतवान्. आमामां दशरथः. अतः दशरथः आवसत्. सुरलोकलब्ध मन्दारमाल्य मधुवासितवासभूमिः दशरथः. भवताम् एकः प्रश्नः भवितुमर्हति. भूमिः इति स्त्रीलिङ्गशब्दः अस्ति, दशरथः इति कथं भवति इति चेत् यस्य वासभूमिः एवं सुगन्धितः अस्ति. तो इदानीं दीर्घसमस्तं पदमस्ति. सुरलोकलब्ध मन्दारमाल्य मधुवासितवासभूमिः इत्यस्ति. केवलं शिरोवेदनां जनयामि इति मा चिन्तयन्तु. यदि समासस्य विग्रहवाक्यं वक्तव्यमस्ति, सुराणां लोकः सुरलोकः, सुरलोके लब्धं सुरलोकलब्धं,
ಸುರಲೋಕಲಬ್ಧಂ ಚ ಮಂದಾರಮಾಲ್ಯಂಚ ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಂ. ಅನಂತರಂ ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಸ್ಯ ಮಧು ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಂ ಮಧು ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಮಧುನಾ ವಾಸಿತಂ ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಮಧುವಾಸಿತಂ. ಅನಂತರಂ ವಾಸಭೂಮಿ ವಾಸಸ್ಯ ಭೂಮಿ ವಾಸಭೂಮಿ ಸುರಲೋಕಲಬ್ಧಮಂದಾರಮಾಲ್ಯಮಧುನಾ ವಾಸಿತಾ ವಾಸಭೂಮಿ ಯಸ್ಯ ಸಹ ದಶರಥಃ. ಏತಾದೃಶೀ ವಾಸಭೂಮಿ ಯಸ್ಯ ಅಸ್ತಿ ಸೋಯಂ ದಶರಥಃ. ಸಹ ದಶರಥಃ ತತ್ರ ರಾಜ್ಯಂ ಕೃತವಾನ್ ಇತಿ ತಾತ್ಪರ್ಯ. ಅತ್ರ ಶಬ್ದಾಃ ಅಪಿ ಬಹು ಸುಂದರಾः ಸन्ति. ಪಶ್ಯन्तु, ಕಥಯಿತುಮಪಿ ಮಂದಾರಮಾಲ್ಯಮಧುವಾಸಿತವಾಸಭೂಮಿः. ಪಠನೇಪಿ ಆನಂದः ಭವತಿ. ಏಕವಾರಂ ಪಠಾಮः. ತಾಮಾವಸದ್ದಶರಥಃ ಸುರವಂದಿತೇನ ಸಂಕ್ರಂದನೇನ ವಿಹಿತಾಸನ ಸಂವಿಭಾಗಃ ಬೃಂದಾರಕಾರಿ ವಿಜಯೇ ಸುರಲೋಕಲಬ್ಧ ಮಂದಾರಮಾಲ್ಯ ಮಧುವಾಸಿತವಾಸಭೂಮಿಃ. समीचीनं स्पष्टमभवत्. तर्हि अयोध्या नाम नगरी अस्ति, तत्र दशरथो नाम राजा बभूव इति अर्थः. काचित् कुत्र विहित अस्ति वदतु? विहितं कृतं कल्पितम् इत्यर्थः. आसनविभागः तस्य निमित्तं कल्पितम् आसीत्. विहितासनसंविभागः. वृन्दारका देवाः, इंद्रादयः देवाः सन्ति किल. वृन्दारका दैवतानि देवता पुंसि वा स्त्रियाम् इति अमरकोशे अस्ति. पृच्छतु महोदय. संक्रन्दनः इन्द्रः देवेन्द्रः शक्रः, तेन आसनभागः कल्पितः भवति. संक्रन्दनेन वृन्दारक मंदार शब्द सौंदर्यं सम्यक् अस्ति. वासभूमिः निवासभूमिः मंदार मधुवासित वासभूमिः. आमामां वासित वासभूमिः. अग्रिमं पठामः. साधु. इदानीं पुनः वाद्यं गीतं वाद्यम् इत्युक्तं किल. इदानीं वाद्यमस्ति नाम गद्यम् अस्ति अग्रे. एतदेकं गद्यं बहु सुन्दरमस्ति. प्रथमं मध्ये मध्ये पदविभागं कृत्वा पठामि, भवन्तः पठन्तु. अथास्मिन् अनपत्यतया दूयमानमानसे पुत्रार्थं क्रतुमश्वमेधं विधातुं मन्त्रिभिः समं मंत्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः महर्षेः अंगदेशसंगतावग्रह निग्रहशौण्डस्य विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवो भविता कुमाराणामिति सनत्कुमारोदीरितं पुरावृत्तम् अस्मै दशरथाय कथयामास. पदविभागं पठामि. अथ अस्मिन् अनपत्यतया दूयमानमानसे पुत्रार्थं क्रतुम् अश्वमेधं विधातुं मन्त्रिभिः समं मन्त्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः महर्षेः
ಅಂಗತ ಅಂಗದೇಶ ಸಂಗತಾವಗ್ರಹ ನಿಗ್ರಹ ಶೌಂಡಸ್ಯ ವಿಭಾಂಡಕಸೂನೋಃ ಅವಶ್ಯಂ ಋಷ್ಯಶೃಂಗಸ್ಯ ಪ್ರಸಾದಾತ್ ಪ್ರಭವಃ ಭವಿತಾ ಕುಮಾರಾಣಾಂ ಇತಿ ಸನತ್ಕುಮಾರೋದೀರಿತಂ ಪುರಾವೃತ್ತಂ ಅಸ್ಮೈ ದಶರಥಾಯ ಕಥಯಾಮಾಸ. ದಶರಥಸ್ಯ ಅಪತ್ಯಾನಿ ನಾಸನ್. ಅಪತ್ಯಂ ಸಂತಾನಃ ನಾಸೀತ್, ಪುತ್ರಃ ವಾ ಪುತ್ರೀ ವಾ ಅಪತ್ಯಂ ಇತ್ಯುಚ್ಯತೆ. ದಶರಥಃ ಅನಪತ್ಯಃ ಆಸೀತ್. ಅನಪತ್ಯಃ ಆಸೀತ್ ಯದಾ ಉಚ್ಯತೆ ಏಕಃ ವಿಷಯಃ ಸ್ಮರ್ತವ್ಯಃ. ದಶರಥಸ್ಯ ಕೌಸಲ್ಯಾ ಕೈಕೇಯಿ ಸುಮಿತ್ರಾ ಇತಿ ತಿಸ್ರಃ महिष्यः, ರಾಜಮಹಿಷ್ಯः. ರಾಜಾನೋ ಬಹುವಲ್ಲಭಾः ಇತಿ ಕದಾಚಿತ್ ಅನ್ಯಾः अपि पत्न्यः आसन् इति मन्ये. पूर्वं दशरथस्य एका पुत्री आसीत्. अनन्तर पैराग्राफ् मध्ये एव अस्ति, तस्याः नाम शान्ता इति. सः किं चिन्तितवान् दशरथः, तस्य यौवनकाले यदा पत्नी आसीत् एका पुत्री जाता. पार्श्वे अन्यः देशः अङ्गदेशः आसीत्. तत्र एकः राजा आसीत्, तस्य नाम रोमपादः इति. सः दशरथं प्रार्थितवान्, मम अपत्यानि एव न सन्ति, किं करोमि इति. तदा दशरथः चिन्तितवान् इति मन्ये, मम अग्रे पुत्राः पुत्र्यः बहवः जायन्ते इति चिन्तितवान् इति मन्ये. स्वपुत्रीं तस्मै दत्तवान्. तदग्रिम अस्ति, इदानीम् अत्र नास्ति, तदग्रे अस्ति. किन्तु पट्टमहिषीषु जाता नास्ति, अतः दशरथः अनपत्यः इत्येव. तस्मात् दशरथः अनपत्यः इत्युच्यते. अतः पुत्रीं तां तु दत्तवान् अस्ति, अनन्तरं सन्तानः न जातः. तदा सः तस्य मानसं दूयमानम् आसीत्. दूयमानं दुःखम् अनुभवत् आसीत् तस्य मनः. दशरथः दूयमानमानसः आसीत्. अत्र मनस्सु शब्दः नास्ति, मानसशब्दः अस्ति. दूयमानं मानसं यस्य सः दूयमानमानसः दशरथः. दशरथः इदानीं कीदृशः अस्ति, दूयमानमानसः अस्ति. तस्य मनः इदानीं दुःखम् अनुभवत् अस्ति. तादृशः दशरथः. किमर्थं दुःखम् अनुभवति, अनपत्यतया. अपत्यं नास्ति, अनपत्यता अस्ति. तया अनपत्यतया दूयमानमानसे दशरथे. सप्तमी प्रयोगः सर्वत्र अस्ति चम्पूरामायणे. तदर्थं सः किं चिन्तितवान्, वसिष्ठेन सह समालोचनं कृतवान्. वसिष्ठः किम् उक्तवान्, अपत्यानि न सन्ति चेत् तदर्थं यज्ञः करणीयः. पुत्रकामेष्टि इति भवन्तः श्रुतवन्तः इति मन्ये, तदग्रे अस्ति. पुत्रकामेष्टिः नाम आरम्भे अश्वमेधं कृत्वा तदनन्तरं पुत्रकामेष्टिः करणीया अस्ति. अतः वसिष्ठः किम् उक्तवान् इति चेत् प्रथमम् अश्वमेधस्य आचरणं करणीयं. किमर्थं, पुत्रार्थं, पुत्राणां निमित्तम् अश्वमेधं क्रतुं. क्रतुः यज्ञः. कं यज्ञम् इति चेत् अश्वमेधम्. अश्वमेधं क्रतुं विधातुं नाम कर्तुम्, आचरितुं, विधातुं. तदर्थं सः मन्त्रिभिः सह अथवा मन्त्रिभिः समं मन्त्रयमाणे सति मन्त्रिभिः सह समालोचनं कुर्वन् अस्ति. मन्त्रयते, समालोचनं करोति इत्यर्थः. कैः सह, मन्त्रिभिः सह. सह इत्यर्थे समम् इति अव्ययं प्रयुक्तमस्ति. सह समं द्वयमपि समानम्. अहं मित्रेण सह गच्छामि, मित्रेण समं गच्छामि, द्वयमपि समानम्. अतः इदानीं मन्त्रिभिः सह मन्त्रयमाणः अस्ति दशरथः. मन्त्रयमाणः समालोचनं कुर्वन् अस्ति. एवं यदा समालोचनं कुर्वन् अस्ति तदा मन्त्रयमाणे दशरथे. तदा दशरथस्य मन्त्री सुमन्त्रः सः एकं प्रसङ्गं स्मृतवान्. कः प्रसङ्गः इति चेत्, पूर्वं कश्चन महर्षिः सनत्कुमारः इति एकः महर्षिः, बहुपूर्वं 25 वर्षेभ्यः पूर्वम् इति चिन्तयतु. सः दशरथस्य आस्थानम् आगतवान् आसीत्. तदा दशरथः उक्तवान् किं करोमि इति. तदा सः उक्तवान् आसीत्,
ಭವಾನ್ ಏವಂ ಕರೋತಿ ಚೇತ್ ಭವತಃ ಅಪತ್ಯಾನಿ ಭವಿಷ್ಯಂತಿ. ಕಿಂ ಕರೋತಿ ಚೇತ್ ಇತಿ ಚೇತ್ ತದರ್ಥಂ ಏಕಃ ಉಪಾಯಃ ಅಸ್ತಿ. ಕಃ ಇತಿ ಚೇತ್ ಭವತಾ ಅಶ್ವಮೇಧಯಜ್ಞಃ ಕರಣೀಯಃ ಪುತ್ರಕಾಮೇಷ್ಟಿಃ ಅಪಿ ಕರಣೀಯ. ತದಪಿ ಕಃ कारयेत् इति चेत् महर्षिः ऋष्यशृङ्गः तद् कार्यं कुर्यात्. किमर्थमिति चेत् ऋष्यशृङ्गस्य बहु वैशिष्ट्यमस्ति. ऋष्यशृङ्गः इति जानन्ति इति भवन्तः जानन्ति इति मन्ये. अहं किञ्चित् अभिमानेन गर्वेण सर्वदापि वदामि, मम जन्मस्थलमपि शृङ्गगिरिः इति. ऋष्यशृङ्गः आसीत् इति कारणतः शृङ्गगिरिः इति तस्य नाम. अस्माकं ऋष्यशृङ्गः इति अहं वदामि, विनोदार्थं वदामि. ऋष्यशृङ्गः तस्य एकं वैशिष्ट्यमासीत्. सः तत्र तापः आचरितवान्. सः यत्र यत्र गच्छति तत्र वृष्टिर्भवति. कदाचित् अङ्गदेशे वृष्टिरेव नासीत्. कानिचित् वर्षाणि अङ्गदेशे अवग्रहः जातः. अवग्रहः वृष्टिप्रतिबन्धः अनावृष्टिः इत्यर्थः. अङ्गदेशे अनावृष्टिः जाता आसीत्. तदा किं कृतवान् अङ्गदेशस्य राजा रोमपादः. सः रोमपादः किं कृतवान् इति चेत् अन्यान् पृष्टवान्. ते उक्तवन्तः ऋष्यशृङ्गः आगच्छति चेत् वृष्टिर्भवति इति. अतः ऋष्यशृङ्गम् आनेतुं सः स्वनगरतः महिलाः प्रेषितवान्. विशिष्टा कथा अस्ति. सः महिलाः एव न दृष्टवान् आसीत् ऋष्यशृङ्गः इत्यादि. अतः सः आकृष्टः सन् अनन्तरम् आगतवान् इत्यादि कथा अस्ति. यदा सः अङ्गदेशम् आगतवान् अनुक्षणं वृष्टिः जाता. तदा रोमपादस्य अत्यन्तं सन्तोषः जातः. किं कृतवान्? स्वपुत्रीं तस्मै दत्त्वा विवाहं कारितवान्. रोमपादस्य पुत्री नाम का? दशरथस्य पुत्री शान्ता इति तस्याः नाम. अतः रोमपादः स्वपुत्रीं ऋष्यशृङ्गाय दत्तवान् आसीत्. अतः सः ऋष्यशृङ्गः, अत्र दीर्घः शब्दः अस्ति पश्यन्तु, महर्षेः अङ्गदेशसङ्गतावग्रहनिग्रहशौण्डस्य. अङ्गदेशः कश्चन देशः. महाभारतकाले कर्णः तस्य राजा आसीत्. अङ्गदेश अङ्गराज इति उच्यते किल. अंगदेशे संगतम् आगतम् अंगदेशसंगतः यः अवग्रहः. अवग्रहः नाम अनावृष्टिः. तस्याः अनावृष्टेः निग्रहणे अयं शौण्डः. शौण्डः नाम दक्षः, कुशलः, निपुणः. एषः आगच्छति चेत् वृष्टिः आगच्छति, अनावृष्टिः अपगच्छति. स अनावृष्टेः निग्रहणे अत्यन्तं समर्थः. अतः अंगदेशसंगतावग्रहनिग्रहशौण्डस्य इति शब्दस्य अर्थः अंगदेशे आगतस्य अवग्रहस्य नाम वृष्टिप्रतिबन्धस्य निग्रहणे समर्थः ऋष्यशृङ्गः. तस्य ऋष्यशृङ्गस्य महर्षेः ऋष्यशृङ्गस्य सः कस्य पुत्रः? विभाण्डकसूनोः. सूनुः पुत्रः. कस्य सूनुः? विभाण्डकमहर्षेः पुत्रः. विभाण्डकसूनोः इत्यस्य ऋष्यशृङ्गस्य, विभाण्डकमहर्षेः पुत्रस्य ऋष्यशृङ्गस्य प्रसादात् अवश्यं प्रभवः भविता. अवश्यं नाम निश्चयेन. प्रभवः उत्पत्तिः भविता. केषामिति चेत् पुत्राणाम् उत्पत्तिः निश्चयेन भविता इति कः उक्तवान् आसीत्? एतत् सर्वं सनत्कुमारः उक्तवान् आसीत्. सनत्कुमारः उक्तवान् आसीत् महर्षिः विभाण्डकः इति कश्चन अस्ति, तस्य पुत्रः ऋष्यशृङ्गः इत्यस्ति. सः कदाचित् अङ्गदेशं गतवान्. तावत्पर्यन्तम् अङ्गदेशे या अनावृष्टिः आसीत् तस्याः निग्रहणं कृतवान् सः. तं महर्षिं ऋष्यशृङ्गम् आनयति चेत् तस्य प्रसादात् नाम तस्य अनुग्रहात् निश्चयेन पुत्राणाम् उत्पत्तिः भविष्यति इति कः उक्तवान्? सनत्कुमारः उक्तवान् आसीत्. किन्तु दशरथः
बहूनि राजकार्याणि तस्मात् कारणात् सः तं विषयं विस्मृतवान् आसीत्। इदानीं सुमन्त्रः तं विषयं पुनः स्मारितवान्। पुरावृत्तम् अस्मै दशरथाय कथयामास। बहुपूर्वं प्रवृत्तम् इदं। पुरावृत्तं बहुपूर्वं प्रवृत्तम् एतं प्रसङ्गं सः दशरथाय कथयामास। दशरथाय सः उक्तवान्, निवेदितवान् इत्यर्थः। इदानीं पश्यन्तु, अथ अस्मिन् दशरथे अनपत्यतया सन्तानहीनतया दूयमानमानसे दशरथे, दशरथः यदा दुःखमनुभवन्नासीत् तदा पुत्रार्थं सन्तानप्राप्तिनिमित्तं कर्तुम् अश्वमेधयज्ञं विधातुं कर्तुं मन्त्रिभिः समं सचिवैः सह मन्त्रयमाणे दशरथे, यदा मन्त्रयमाणः आसीत्, मन्त्रयते इति क्रियापदं, शानच प्रत्ययान्तं रूपं, वर्तते वर्तमानः इति भवति, मन्त्रयते मन्त्रयमाणः इति भवति। दशरथे एवं मन्त्रयमाणे सति सुमन्त्रः प्रहृष्टमनाः। प्रहृष्टमनाः इति एकवचनं वा बहुवचनं वा? पूर्वमेकः शब्दः आगतः आसीत् तादृशः। सः वाल्मीकिः अत्यन्तं सन्तुष्टः भवति इति कुत्रापि आगतमासीत् न वा? अस्तु, अनन्तरं पश्यन्तु। इदानीं प्रहृष्टमनाः सः दशरथः महर्षेः अंगदेशसंगतावग्रहनिग्रहशौण्डस्य अर्थम् उक्तवान् अस्मि। अंगदेशे आगतस्य प्रतिबन्ध वृष्टिप्रतिबन्धस्य, अवग्रहः वृष्टिप्रतिबन्धः, तस्य निग्रहणे दक्षस्य कुशलस्य, शौण्डशब्दस्य दक्षः कुशलः समर्थः इति अर्थः। तस्य विभाण्डकसूनोः, विभाण्डकस्य पुत्रस्य महर्षेः ऋष्यशृङ्गस्य प्रसादात् अवश्यं ऋष्यशृङ्गस्य इत्यस्य, अवश्यम् इत्यस्य अन्वयः अवश्यं भविता, कुमाराणां प्रभवः अवश्यं भविता। भविता नाम भविष्यति। दशलकाराः सन्ति किल, तत्र भविष्यत्कालार्थे लुट् इत्येकः लकारः अस्ति। भविता, भवितारो, भवितारः, लुट् लकारस्य रूपम्। अर्थस्तु भविता नाम भविष्यति। अतः पुत्राणाम् उत्पत्तिः भविष्यति इति पुरावृत्तं, पूर्वं प्रवृत्तं विषयं सः दशरथाय कथयामास। सनत्कुमार उदीरितम्, उदीरितं नाम उक्तं, सनत्कुमारेण उदीरितं, सनत्कुमारोदीरितं पुरावृत्तम् अस्मै दशरथाय कथयामास। सर्वे शब्दाः ज्ञाताः वा? पुरावृत्तं बहुपूर्वं प्रवृत्तम् अस्मै दशरथाय कथयामास। किञ्चिद् वेगेन गद्यम् एकवारं पठामः इदानीम्। अथास्मिन्ननपत्यतया दूयमानमानसे पुत्रार्थं क्रतुमश्वमेधं विधातुं मन्त्रिभिः समं मन्त्रयमाणे दशरथे सुमन्त्रः प्रहृष्टमनाः महर्षेरङ्गदेशसङ्गतावग्रहनिग्रहशौण्डस्य विभाण्डकसूनोः अवश्यं ऋष्यशृङ्गस्य प्रसादात् प्रभवो भविता कुमाराणामिति सनत्कुमारोदीरितं पुरावृत्तमस्मै दशरथाय कथयामास। ज्ञातं? कष्टमभवत् वा? अस्ति। इदानीं पूर्वम् एवं प्रवृत्तमासीत् इति विषयं सर्वं दशरथम् उक्तवान्। कः? सुमन्त्रः उक्तवान्।
दशरथस्य तदा इदानीम् अत्यन्तं सन्तोषः अभवत्। झटिति सः ऋष्यशृङ्गम् आनेतुं व्यवस्थां कृतवान्। अग्रिमगद्यमस्ति सोऽपि सुमन्त्रवचनात् शान्ताधिः शान्ताकुटुम्बिनं सम्बन्धिनं मुनिमानीय वसिष्ठादिष्टम् अश्वमेधाध्वरं सरयूरोधसि विधाय तत्र पुत्र्याम् इष्टिं विधिवत् कर्तुमारभत। समानशब्दान् कथं प्रयुङ्क्ते पश्यन्तु। इदानीं पूर्वतनपद्ये अङ्गदेशसङ्गता वग्रहनिग्रहशौण्डस्य समानशब्दः गकारः पुनः पुनः अस्ति किल, तथैव इदानीम् अत्र वदति सः अपि सुमन्त्रवचनात् शान्ताधिः। दशरथस्य एतावत्पर्यन्तम् आधिः आसीत्। आधिः इति शब्दं श्रुतवन्तो वा? आधिः व्याधिः इति रोगद्वयं। व्याधिः नाम शरीरसम्बद्धाः रोगाः, भिन्नभिन्नरोगाः भवन्ति किल, वयं जानीमः। व्याधिः इत्युच्यते मनस्सम्बद्धः रोगः अस्ति चेत् तस्य आधिः नाम अत्यन्तं व्यथा इत्यर्थः। दशरथस्य एतावत्पर्यन्तं व्यथा आसीत्। का व्यथा आसीत्? अनपत्यता इति कारणात् व्यथा आसीत्। इदानीं सुमन्त्रः तस्य परिहारं सूचितवान्। ऋष्यशृङ्गम् आनयति चेत्, तस्य द्वारा यज्ञं कारयति चेत् पुत्राः भवन्ति, कुमाराणाम्, एकवचनमपि न, कुमारस्य न, कुमाराणां प्रभवः भविता इति सनत्कुमारः उक्तवान् अस्ति इति उक्तवान्। अतः एतस्य आधिः शान्तः अभवत्। शान्ताधिः, सुमन्त्रवचनात् शान्ताधिः। शान्ताधिः नाम शान्तः आधिः, यस्य सः, यस्य मनोरोगः गतः अस्ति तादृशः भूत्वा। कस्मात्? सुमन्त्रस्य वचनात्। सुमन्त्रवचनात् शान्ताधिः सः इदानीं मुनिमानयति। कं मुनिं? शान्ताकुटुम्बिनं। तस्य पत्नी का इति चेत् शान्ता। सा शान्ता मूलतः दशरथस्यैव पुत्री, अतः शान्ताकुटुम्बिनं। शान्तया सह कुटुम्बी अस्ति। शान्ता कारणतः सः गृहस्थः अस्ति, अतः सः शान्ताकुटुम्बी अस्ति। शान्ता कुटुम्बः यस्य सः शान्ताकुटुम्बी, तं शान्ताकुटुम्बिनं सम्बन्धिनं, सः दशरथस्य सम्बन्धी, जामाता एव अस्ति, तं सम्बन्धिनं मुनिम् आनीय, मुनिमानीतवान्। अनन्तरं वसिष्ठः पूर्वं किमुक्तवान् अस्ति? अश्वमेधं यज्ञं कर्तुम् उक्तवान् अस्ति। तदपि करोमि इति चिन्तयित्वा वसिष्ठादिष्टं, वसिष्ठेन आदिष्टम् अश्वमेध अध्वरम्, अध्वरं यज्ञम्, अश्वमेधाध्वरं कुत्र कृतवान् इति चेत् सरयूरोधसी। अयोध्यायाः पार्श्वे सरयूनदी अस्ति। सरयूनद्याः तटे रोधसी, सरयूरोधसी अश्वमेधयज्ञं प्रथमं कृत्वा तत्र एव अनन्तरं पुत्र्याम् इष्टिं, सर्वत्र पुत्रकामेष्टिः इति शब्दः प्रयुज्यते। सा एव इष्टि, पुत्र्या नाम पुत्रनिमित्तका इष्टिः। इष्टिः नाम यागः। पुत्र्या इष्टि, पुत्रनिमित्तका इष्टिः। ताम् इष्टिं नाम पुत्रकामेष्टिं कथं? विधिवत् कर्तुम् आरभत। यथाविधि, कुत्रापि लोपः यथा न भवेत् तथा विधिवत् कर्तुं सः आरभत। सोऽपि नाम दशरथोऽपि सुमन्त्रवचनात्, सुमन्त्रस्य वाक्यात् शान्ताधिः, तस्य मानसिकरोगः शान्तः अभवत्, तादृशः भूत्वा शान्ताकुटुम्बिनं, यस्य पत्नी शान्ता अस्ति तादृशं सम्बन्धिनं स्वबन्धुं मुनिं ऋष्यशृङ्गम् आनीय वसिष्ठेन आदिष्टं, वसिष्ठादिष्टम् अश्वमेधाध्वरम्,
ಅಶ್ವಮೇಧನಾಮಕಂ ಯಜ್ಞಂ ಕುತ್ರ ಸರಯೂರೋಧಸಿ ಸರಯೂನದ್ಯಾಃ ತೀರೆ ವಿಧಾಯ ಕೃತ್ವಾ ವಿಧಾಯ ಅನಂತರಂ ತತ್ರ ಪುತ್ರ್ಯಾಂ ಇಷ್ಟಿಂ ಪುತ್ರ ಸಂಬಂಧಿನೀಂ ಇಷ್ಟಿಂ ನಾಮ ಪುತ್ರಕಾಮೇಷ್ಟಿಂ ವಿಧಿವತ್ ಕರ್ತುಂ ಆರಬ್ಧವಾನ್. ಸರ್ವೇ ಶಬ್ದಾಃ ಜ್ಞಾತಾಃ ವಾ? ಕುत्रापि ಸಂಶಯः चेत् पृच्छन्तु. तर्हि एकवारं पठामः. मध्ये संधिम् अहं न उक्तवान्. सुमन्त्रवचनात् शान्तादिः सुमन्त्रवचनात् शान्तादिः इति भवति. सन्धिः भवति, शुत्वसन्धिः भवति. पश्यामः इदानीं. सोऽपि सुमन्त्रवचनात् शान्ताधिः शान्ताकुटुम्बिनं सम्बन्धिनं मुनिमानीय वसिष्ठादिष्टम् अश्वमेधाध्वरं सरयूरोधसी विधाय तत्र पुत्र्यामिष्टिं विधिवत् कर्तुमारभत. पृच्छतु भगिनि. सरयू नद्याः तीरे रोधः नाम कूलं तीरम् इत्यर्थः. तीरे इत्यर्थः. सरयू रोधसी. आम् आम् सत्यं. रोधस् शब्दः मनसि इति यथा वदति रोधसी. सकारान्त नपुंसकलिङ्गशब्दः. रोधः रोधसी रोधांसि. सरयू रोधसी. कृत्वा इत्यर्थः. विधाय अश्वमेधयागं कृत्वा अनन्तरं पुत्रकामेष्टिं विधिवत् कर्तुं सः आरब्धवान्. वसिष्ठेन आदिष्टं. वसिष्ठः आदिष्टवान् किमिति? अश्वमेधम् आचरतु इति प्रथमम् आदिष्टवान् आसीत्. तदपि कृत्वा वसिष्ठादिष्टम् अश्वमेधाध्वरं कृत्वा अनन्तरम् एतेन उक्तमस्ति किल ऋष्यशृङ्गः आनेतव्यः इति. आनीय तद्वारा पुत्र्यामिष्टिं कारितवान्. आदिष्टं वसिष्ठेन आदिष्टं वसिष्ठादिष्टं. वसिष्ठः आदिष्टवान्, आदेशं कृतवान् वसिष्ठः, तेन आदिष्टम्. अश्वमेध अध्वरम्. अध्वरशब्दस्य यज्ञः इत्यर्थः. यज्ञः अश्वमेधयज्ञम्. अश्वमेधाध्वरम्. प्रथमम् अश्वमेधयज्ञं कृत्वा तदनन्तरं पुत्रकामेष्टिं कर्तुम् आरब्धवान्. संशयः अस्ति? अस्ति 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 अस्ति. अन्यत्र कुत्रापि अस्ति. अत्र शान्ताः सम्बन्धिनं तावदेव अस्ति. तावदेव अस्ति. विस्तरेण नास्ति. तदेव संक्षेपं करोति एषः. अस्ति वाल्मीकिरामायणे अस्ति. रामस्य भगिनी एव, किन्तु विस्तरेण सा कथा नास्ति. रामायणे कुत्रापि किञ्चिदस्ति सा कथा. अस्ति अस्ति अस्ति. एषः विषयः अस्ति. आमां वाल्मीकिरामायणेपि अस्ति. उत्तररामचरितम् इत्येकं नाटकमस्ति. नाम श्रुतवन्तो वा? भवभूतिना विरचितं. तत्र इतोपि बहु वैशिष्ट्यमस्ति. अनन्तरं शान्ता तत्र आगच्छति. दशरथस्य राज्ञः सर्वाः आगच्छन्ति. वाल्मीकेः आश्रमम् आगच्छन्ति. तेषां सर्वेषां सङ्गमः भवति. महती कथा अस्ति उत्तररामायणे. किन्तु रामायणेपि अस्ति एषः प्रसङ्गः अस्ति. संशयः अस्ति महोदयस्य? रामायणे अस्ति अस्ति. एतस्य कथापि अस्ति. अस्ति एव निश्चयेन. समीचीनं. जिज्ञासा उत्पन्ना भवति. महोदय चिन्तयति गत्वा एकवारं रामायणं परिशीलनीयं. सा एव इच्छा मम. समीचीनं. पठितवान्? तद् इदानीं दशरथस्य पुत्री सा चेत् रामस्य भगिनी एव भवति किल. वस्तुतः सा जन्म प्राप्तवती दशरथस्य गृहे एव. पार्श्वराज्ये रोमपादः राजा आसीत्. सः एतं प्रार्थितवान् मम अपत्यानि न सन्ति इति. अतः दशरथः तस्मै दत्तवान् ताम्. जन्मना तु रामस्य भगिनी एव सा अस्ति. कुन्त्याः कथां जानीमः किल. कुन्त्याः पिता अन्यः, किन्तु कुन्तिभोजः तां पालितवान् न वा. अनन्तरं सा कुन्ती इति प्रसिद्धा अभवत्. अतः एवमेव शान्ता पिता दशरथः चेदपि अनन्तरं रोमपादस्य पुत्रीत्वेन प्रसिद्धा अभवत्.
अग्रे पश्यामः। पृच्छतु भगिनि। कारितवान्, आं सत्यं। विश्वमेधस्य ऋष्यशृङ्गस्य साहाय्येन अश्वमेधं कृत्वा तदनन्तरं पुत्रकामेष्टिं कारितवान् सः। अग्रे गच्छामः। यज्ञः समाप्तः, इदानीं कर्तुम् आरब्धवान् इत्यस्ति किल, यज्ञः समाप्तः इति चिन्तयन्तु। यज्ञस्य समाप्तौ अन्ते किं क्रियते? पूर्णाहुतिः दीयते न वा? तत्र कुत्रापि मन्दिरे यज्ञः भवति चेत् कदाचित् किं कुर्वन्ति? अन्ते पूर्णाहुति अत्यन्तं प्रधाना भवति। तस्मिन् समये हविः यच्छन्ति। हविः, हविषि, हवींषि, हविष्य शब्दः अस्ति। हविः अर्पयन्ति। हविः केभ्यः यच्छन्ति इति चेत् देवेभ्यः हवींषि यच्छन्ति। इन्द्राय स्वाहा, अग्नये स्वाहा, यमाय स्वाहा इत्यादि उक्त्वा देवेभ्यः हवींषि यच्छन्ति। इदानीं दशरथस्य पुरोहिताः सर्वेपि मिलित्वा किम् आरब्धवन्तः? हविः दातुम् आरब्धवन्तः। हविषः स्वीकर्तारः के इति चेत् देवाः। इन्द्र, अग्नि, यम, वरुण इत्यादयः सर्वेपि देवाः। यस्य यस्य नाम्ना हविः दीयते सः सर्वोऽपि आगच्छेत् खलु। अतः ते सर्वेपि ततः प्रस्थिताः भूलोकम् आगन्तुम्। किन्तु मार्गे किञ्चित् परिवर्तनं भवति। किमिति चेत् तदनु हविराहरणाय धरणौ कृतावतरणाः सर्वे गीर्वाणगणाः शतमख प्रमुखाः चतुर्मुखाय दशमुख प्रताप ग्रीष्मोष्म संप्लोषणम् आवेद्य तेन सह शरणमिति शार्ङ्गधन्वानं मन्वानाः नानाविधप्रस्तुतस्तुतयः क्षीराम्बुराशिमासेदुः। ततः देवलोकतः ते प्रस्थिताः, किन्तु डैरेक्ट् अत्र नागतवन्तः। वस्तुतः प्रस्थिताः ततः। तावता तेषाम् एकं स्मरणम् अभवत्। किमभवत् इति चेत् अस्माकम् इदानीं महती पीडा कस्मात् भवति इति चेत् रावणस्य कारणात् महती पीडा अस्ति इति स्मृतवन्तः। झटिति मार्गपरिवर्तनं कृत्वा कुत्र गतवन्तः? ब्रह्मलोकं गतवन्तः। ब्रह्मलोकं गत्वा ब्रह्माणं निवेदितवन्तः। भूलोके रावणः इत्येकः राक्षसः अस्ति, अस्मान् बहु पीडयति, भवान् किमपि करोतु इति। ब्रह्मा किमुक्तवान्? अहमपि किमपि न कर्तुं न शक्नोमि। किमपि करणीयं चेत् भगवता नारायणेन किमपि करणीयं, श्रीमन्नारायणेन। तर्हि तस्य प्रार्थना करणीया। चलन्तु अहमपि आगच्छामि इति ब्रह्मापि प्रस्थितवान्। ब्रह्माणं स्वीकृत्य एतेपि सर्वेपि देवाः कुत्र गतवन्तः? क्षीरसागरम् आगतवन्तः। इदानीं कुत्र प्रस्थिताः? हविराहरणाय उद्युक्ताः। हविराहरणाय, हविः स्वीकर्तुम्, आहरणं ग्रहणं, हविराहरणाय प्रस्थिताः सर्वेपि देवाः। मार्गपरिवर्तनं कृत्वा सत्यलोकं गत्वा ततः अग्रे ते विष्णुलोकं वैकुण्ठं गतवन्तः इति तात्पर्यम्। एकैकं शब्दं पश्यामः। तदनु नाम तदनन्तरम्। हविराहरणाय, हविषः स्वीकरणाय, हविराहरणम् इति एकः शब्दः। हविराहरणाय, हविषः स्वीकरणाय। धरणौ कृतावतरणाः, ते सर्वेपि भूलोके अवतरणं कृतवन्तः। ते उपरि सन्ति, अधः आवतः किं कृतवन्तः? प्रथमम् अवतरणं कृतवन्तः। उपरिष्टात् आगमनमेव अवतरणम्। अवतरणमेव श्रीमन्नारायणः अवतारं कृतवान् इति वदति किल। अवतारं कृतवान् नाम अवतरणं कृतवान् इत्यर्थः। मङ्गलूरुनगरे मम एकं मित्रमस्ति,
सः MRPL संस्थायाम् उपाध्यक्षः आसीत्. सर्वदा विमानेन सञ्चरति सः वदति कुत्र अस्ति महोदय? अहं बेङ्गळूरुनगरे अस्मि. मङ्गळूरुनगरे कदा आगमिष्यति? 4 वादने मङ्गळूरुनगरे मम अवतारः भविष्यति. अवतारः नाम अवतरणमेव. अवतार विमानस्य अवतारः कदा भविष्यति इति चेत् 4 वादने अवतारः भविष्यति इति. सो एते सर्वेपि इदानीम् अवतारं कृतवन्तः. कुत्र? धरणौ भूमौ कृतावतरणाः, अवतीर्णवन्तः एते सर्वेपि. प्रथमं भूलोकम् आगतवन्तः. भूलोके अयोध्यापर्यन्तं नागताः, अवतरणं कृतवन्तः. के? सर्वे गीर्वाणगणाः. गीर्वाणाः देवाः. गीर्वाणभारती इति वदन्ति किल, ते गीर्वाणगणाः देवगणाः सर्वेपि. के ते इति चेत् शतमखप्रमुखाः. तेषां प्रमुखः कः इति चेत् शतमखः. शतमखः नाम शतक्रतुः इन्द्रः. सो इन्द्रः इति वक्तुं बहवः शब्दाः सन्ति अस्मिन्नेव काव्ये. पश्यन्तु, शतमखप्रमुखाः नाम देवेन्द्रादयः. देवेन्द्रः एव येषां प्रमुखः, ते सर्वे देवगणाः. शतमखप्रमुखाः ते. प्रथमं कुत्र गतवन्तः? चतुर्मुखस्य समीपं गतवन्तः. चतुर्मुखाय ब्रह्मणे किम् आवेदितवन्तः इति चेत् दशमुखप्रतापग्रीष्मोष्मसम्प्लोषणमावेद्य. इदानीं सर्वेषामपि दशमुखः इति कश्चन अस्ति. कः? रावणः. दशमुखस्य प्रतापः, तस्य पराक्रमः अस्ति. रावणस्य पराक्रमस्य ग्रीष्म उष्म. रावणस्य पराक्रमः एव ग्रीष्मकालीन उष्णता. तस्य ग्रीष्मोष्मस्य उष्णस्य उष्मणः संप्लोषणमेव. संप्लोषणं पच्यमानत्वम् इत्युच्यते. बहु अत्यन्तं घर्मः भवति चेत् घर्मेण वयं पच्यमानाः भवामः, तद् संप्लोषणम् इति कथ्यते. पच्यमानाः इत्युक्ते यथा पक्वं भवति तथा स्थितिः भवति. तथा वयमपि बहु महान् घर्मः अस्ति चेत् AC नास्ति चेत् जीवितुमेव न शक्यते इति भवति कदाचित्. उष्मसम्प्लोषणं भवति, उष्णेन पक्वीभवनं भवति. तथा भवन्तः ते तद् आवेदितवन्तः तम्. इदानीं रावणः अस्ति, तस्य पराक्रमः अस्ति. पराक्रमस्य उष्णतावशात् वयं सर्वेपि पच्यमानाः स्मः इति तद् ब्रह्माणम् आवेदितवन्तः. आवेदितवन्तः, निवेदितवन्तः. एवम् आवेद्य निवेद्य. किम् आवेद्य? संप्लोषणम् आवेद्य. किं संप्लोषणं? दशमुख प्रताप ग्रीष्मोष्ण संप्लोषणं. तद् आवेद्य. तदा ब्रह्मा किम् उत्तरम् उक्तवान्? अहं न उपायवक्ता. कः इति चेत् श्रीमन्महाविष्णुः एव. अतः तेन सह, तेन ब्रह्मणा सह शार्ङ्गधन्वानं शरणं मन्वानाः. कः शरणम् इति चेत् शार्ङ्गधन्वा. महाविष्णोः धनुः अस्ति, तस्य नाम शार्ङ्गम् इति नाम. शार्ङ्गम् विष्णुसहस्रनाम्नि कुत्रापि अस्ति. शार्ङ्गी धन्वी इत्युच्यते. शार्ङ्गं धनुः यस्य सः शार्ङ्गधन्वा. रामस्य धनुषः नाम किम्? कोदण्डः. कोदण्डः शब्दं श्रुतवन्तः? कोदण्डरामः. शिवस्य धनुषः नाम किम्? पिनाकः. पिनाकपाणी सा अस्ति न वा? एवमेव अर्जुनस्य धनुषः नाम गाण्डीवम्. अनन्तरं न पृच्छामि, त्रीणि एव. अतः अस्य विष्णोः धनुषः नाम किम् इति चेत् शार्ङ्गम्. अतः शार्ङ्गधन्वा नाम श्रीमन्महाविष्णुः. तं शार्ङ्गधन्वानं. शार्ङ्गधन्वा, शार्ङ्गधन्वानौ, शार्ङ्गधन्वानः इति नकारान्तशब्दः. तस्य द्वितीय एकवचनं. शार्ङ्गधन्वानमेव शरणं मन्वानाः. विष्णुं शरणं मन्वानाः. सः एव शरणम् इति मन्वानाः चिन्तयन्तः. मनुते चिन्तयति. एवं मन्यमानाः मन्वानाः ते सर्वे. तदर्थं कुत्र गतवन्तः? विष्णोः वासस्थानं कुत्र अस्ति? क्षीरसागरे अस्ति. क्षीराम्बुराशिम्,
अंबुराशिः सागरः क्षीरसागरम् आसेदुः प्राप्तवन्तः। कथं प्राप्तवन्तः इति चेत् नानाविध प्रस्तुतस्तुतयः। गत्वा विष्णोः सन्तोषः करणीयः। सन्तोषः करणीयः चेत् किं करणीयं? स्तुतिः करणीया। तदर्थं नानाविधस्तुतिः कुर्वन्तः। नानाविधप्रस्तुतस्तुतयः, नानाविधाः स्तुतिः प्रस्तुतिः कुर्वन्तः, विविधप्रकारैः स्तुतिः कुर्वन्तः क्षीरसागरम् आगतवन्तः। पश्यन्तु, प्रस्थितं तु कुत्र इति चेत् हविराहरणाय प्रस्थितं। ततः सत्यलोकं गत्वा ततः वैकुण्ठम् आगतवन्तः। इदानीम् एतत् सर्वं क्षणाभ्यन्तरे समाप्यते। बहु काल आवश्यकः इति मा चिन्तयन्तु। मनोवेगेन वायुवेगेन मनोवेगेन गच्छन्ति ते सर्वे। अतः तर्हि तदनन्तरं हविराहरणाय, हविषः ग्रहणाय स्वीकरणाय धरणौ कृतावतरणाः, भूमौ अवतारं कृतवन्तः सर्वे गीर्वाणगणाः, सर्वे देवगणाः, देवगणीयाः सर्वेपि, शतमखप्रमुखाः, देवेन्द्रादयः, देवेन्द्रप्रमुखाः ते। प्रथमं चतुर्मुखाय ब्रह्मणे दशमुखप्रतापग्रीष्मोष्मसम्प्लोषणमावेद्य, रावणस्य पराक्रमः यः अस्ति सः एव ग्रीष्मोष्म, तस्य सम्प्लोषणं पच्यमानत्वं तम् आवेद्य तेन सह, तेन ब्रह्मणा सह शार्ङ्गधन्वानं शरणं मन्वानाः, श्रीमन्नारायणं शरणं मन्यमानाः, अस्माकं शरणं महाविष्णुः एव इति चिन्तयन्तः नानाविधप्रस्तुतस्तुतयः, नानाविधाः स्तुतिः प्रस्तुतीकुर्वन्तः क्षीराम्बुराशिं क्षीरसागरम् आसेदुः प्राप्तवन्तः। आसेदुः प्राप्तवन्तः। सर्वे शब्दाः ज्ञाताः वा? किञ्चिदिव ज्ञाताः इव वा अभवन्? प्रश्न। आसेदुः ससाद सेदतुः सेदुः इति क्रियापद। ससाद सेदतुः सेदुः, आ इति उपसर्ग। आससाद आसेदतुः आसेदुः प्राप्तवन्तः इत्यर्थः। षद् विचरणगत्यवसाधनेषु ससाद सेदतुः सेदुः लिट्लकारस्य रूपमेतत्। ससाद षद् धातुः, षद् विशरणगत्यवसाधनेषु षद्लृ इत्यपि उच्यते कदाचित्। प्रश्नः मन्वानाः, मन्यमानाः, चिन्तयन्तः, चिन्तयन्तः मन्वानाः, गत्यवसाधनेषु इति धातुः। शतमखः देवेन्द्रः। देवेन्द्र किमर्थम् इति चेत् स्वर्गलोकस्य अधिपतिः इन्द्रः अस्ति किल। इन्द्रः इति तस्य नाम नास्ति। इन्द्रः इति एका पदवी। यदा इदानीं प्रधानमन्त्री अस्ति, इदानीं कः प्रधानमन्त्री अस्ति? नरेन्द्रमोदी। नरेन्द्रमोदी प्रधानमन्त्री अस्ति इत्युक्ते 10 वर्षाणाम् अनन्तरम् अन्यः भवितुमर्हति। एवम् इन्द्रः कः इति चेत् यः 100 यज्ञान् करोति, शतक्रतुः भवति, सः देवेन्द्रः भवति। क्रतुः इत्यस्य, यज्ञः इत्यस्य मखः इत्येकः शब्दः अस्ति। मखः नाम यज्ञः इत्यर्थः। यः 100 यज्ञान् करोति सः देवलोके इन्द्रः भवति। अहं 100 यज्ञान् करोमि चेत् श्वः अहमपि देवेन्द्रः भवितुं शक्नोमि। अतः इदानीं यः देवेन्द्रः अस्ति सः किं करोति? सः बहु बुद्धिमान्। कोऽपि यज्ञं कुर्वन् अस्ति चेत् 100 यज्ञाः समाप्ताः यथा न भवेयुः तथा उपायं करोति। यज्ञाश्वम् अपहरति अथवा रम्भाम् उर्वशिवं प्रेषयति, किमपि करोति सः। अतः इदानीं यः देवेन्द्रः अस्ति तस्य नाम पुरन्दरः इति। तस्य नाम पुरन्दरः। इन्द्रः इति तु पदवी अस्ति। अतः सः शतमखः नाम देवेन्द्रः इत्यर्थः। क्षीराम्बुराशिः। अम्बुराशिः नाम समुद्रः। कः समुद्रः? क्षीरसमुद्रः। क्षीरसमुद्रः अस्ति। तत्र भगवतः विष्णोः वासः वैकुण्ठे। स्तुतिं कुर्वन्तः गतवन्तः इति वर्णनं कृतमस्ति। का स्तुतिः? श्लोकद्वयं पठामः।
ಸಂತಾಪಘ್ನಂ ಸಕಲ ಜಗತಾಂ ಶಾರ್ಂಗಚಾಪಾಭಿರಾಮಂ ಲಕ್ಷ್ಮೀ ವಿದ್ಯುಲ್ಲಸಿತಂ ಅತಸೀ ಗುಚ್ಛಸಚ್ಛಾಯಕಾಯಂ ವೈಕುಂಠಾಖ್ಯಂ ಮುನಿಜನಮನಶ್ಚಾತಕಾನಾಂ ಶರಣ್ಯಂ ಕಾರುಣ್ಯಾಪಂ ತ್ರಿದಶ ಪರಿಷತ್ ಕಾಲಮೇಘಂ ದದರ್ಶ ಸಂತಾಪಘ್ನಂ ಸಕಲ ಜಗತಾಂ ಶಾರ್ಂಗಚಾಪಾಭಿರಾಮಂ ಲಕ್ಷ್ಮೀ ವಿದ್ಯುಲ್ಲಸಿತಂ ಅತಸೀ ಗುಚ್ಛ ಸಚ್ಛಾಯಕಾಯಂ ವೈಕುಂಠಾಖ್ಯಂ ಮುನಿಜನಮನಶ್ಚಾತಕಾನಾಂ ಶರಣ್ಯಂ ಕಾರುಣ್ಯಾಪಂ ತ್ರಿದಶ ಪರಿಷತ್ ಕಾಲಮೇಘಂ ದದರ್ಶ. ಸೆ ವೈಕುಂಠಂ ಗತವಂತಃ ತೇ ಗತ್ವಾ ಪ್ರಥಮಂ ವೈಕುಂಠಂ ದೃಷ್ಟವಂತಃ. ವೈಕುಂಠ ಶಬ್ದಸ್ಯ ಅತ್ರ ಅರ್ಥದ್ವಯಮಸ್ತಿ. ವೈಕುಂಠಃ ಇತಿ ವೈಕುಂಠಂ ಇತಿ ನಗರಸ್ಯ ನಾಮ. ವಿಷ್ಣೋಃ ವಾಸಃ ಯತ್ರ ಅಸ್ತಿ ವೈಕುಂಠಂ ತದಪಿ ವೈಕುಂಠಂ ಭಗವಾನ್ ವಿಷ್ಣುಃ ಅಪಿ ವೈಕುಂಠಃ ಸಹ ತಸ್ಯಾಪಿ ವೈಕುಂಠಂ ಇತಿ ನಾಮ. ವೈಕುಂಠ ಶಬ್ದಸ್ಯ ಅರ್ಥಃ ಅಸ್ತಿ ವಸ್ತುತಃ ಕುಂಠಂ ನಾಮ ಪಾಪಂ ಇತ್ಯರ್ಥಃ. ವಿಗತಂ ಕುಂಠಂ ಯೇಷಾಂ ತೇ ವಿಕುಂಠಾಃ, ಯೇಷಾಂ ಪಾಪಂ ನಾಸ್ತಿ ತೇ ವಿಕುಂಠಾಃ. ವಿಕುಂಠಾನಾಂ ಇದಂ ವೈಕುಂಠಂ, ಪಾಪರಹಿತಾನಾಂ ಏಕಂ ಸ್ಥಾನಂ ತಸ್ಯ ವೈಕುಂಠಂ ಇತಿ ನಾಮ ಅಸ್ತಿ. ಅತಃ ವೈಕುಂಠನಗರಮಸ್ತಿ, ಪಾಪರಹಿತಾನಾಂ ಸ್ಥಾನಮಸ್ತಿ. ಭಗವಾನ್ ವಿಷ್ಣುರಪಿ ವೈಕುಂಠಃ. ಸರ್ವೇ ವಿಷ್ಣು ಸಾಯುಜ್ಯಂ ಪ್ರಾಪ್ನುವಂತಿ ಇತ್ಯುಕ್ತೆ ಭಗವಂತಂ ವಿಷ್ಣುಮೇವ ಪ್ರಾಪ್ನುವಂತಿ ಇತ್ಯರ್ಥಃ. ಅತಃ ವೈಕುಂಠಂ ತೇ ಪ್ರಾಪ್ತವಂತಃ. ಅತ್ರ ಕವಿಃ ಕಿಂ ಕರೋತಿ ಇತಿ ಚೇತ್ ವೈಕುಂಠಾಖ್ಯಂ ಕಾಲಮೇಘಂ ದದರ್ಶ. ವೈಕುಂಠಃ ನಾಮ ಅತ್ರ ಕೀದೃಶಃ ನಾಗರಂ ಕೇವಲಂ ನ, ಭಗವಾನ್ ವಿಷ್ಣುಃ अस्ति. ವಿಷ್ಣುಃ ಕೀದೃಶಃ अस्ति इति चेत् एक महान् कालमेघः. कृष्णवर्णः मेघः अस्ति. विष्णोः वर्णः नीलवर्णः किल, नीलवर्णः नाम कृष्णवर्णः एव. अतः नीलमेघं कालमेघं ददर्श. कः ददर्श इति चेत् त्रिदश परिषत्. परिषत् समूहः, त्रिदशानां परिषत्. शब्दं श्रुतवन्तो वा? त्रिदशाः नाम के? देवाः. किमर्थं देवाः त्रिदशाः? सर्वेषाम् अस्माकं मनुष्याणां चतस्रः दशाः भवन्ति. शैशवं, बाल्यं, कौमारम्, अनन्तरं वार्धकम् इति चतस्रः दशाः भवन्ति. किन्तु यौवनमपि अस्ति तत्र. बाल्यं कौमारं द्वयमपि योजयति चेत् शैशवं बाल्यम् एकमेव चेत् बाल्यम् अनन्तरं कौमारम् अनन्तरं यौवनम् अनन्तरं वार्धकम् इति. देवाः वृद्धाः न भवन्ति. यत्र कुत्रापि सीरियल् मध्ये भवन्तः वृद्धं देवेन्द्रं दृष्टवन्तो वा? ब्रह्मणः भवति सः पितामहः, सः स्वयमेव पितामहः. देवेन्द्राः सर्वदापि कदा युवकाः एव तिष्ठन्ति. किमर्थमिति चेत् तेषां तिस्रः एव दशाः भवन्ति, त्रिदशाः ते. अतः त्रिदशानां परिषत्. परिषत् शब्दस्य समूहः इत्यर्थः. त्रिदश परिषत् किम् अकरोत् इति चेत् कालमेघं ददर्श. कालमेघम् अपश्यत्. एकं कृष्णवर्णं मेघं दृष्टवन्तः. विष्णुं ददर्श इति न वदति, कालमेघं ददर्श. किमर्थमिति चेत् कालमेघे ये अंशाः भवन्ति ते सर्वेपि अंशाः अत्रापि सन्ति. कथम् इति चेत् सः वदति संतापघ्नं सकलजगतां. मेघः किं करोति इति चेत् जगति सर्वत्र तापः उत्पन्नः भवति. तदा मेघः एकवारं वर्षति चेत् किं करोति? सर्वं तापं संतापम् उष्णतां हन्ति. अतः मेघोऽपि संतापघ्नः. संतापं हन्ति इति संतापघ्नः. इदानीं महती वृष्टिरस्ति. पक्षात् पूर्वं वृष्टिरेव नास्ति इति सर्वत्र देवालयेषु पूजाकारिता न वा? अतः अतीव सन्तापः आसीत्. इदानीं मेघः सन्तापघ्नः आगतः. अतः विष्णुः
ಸಂತಾಪಗ್ನಃ ಅಸ್ತಿ ಸಕಲ ಜಗತ ಮೇಘೋಪಿ ಸಂತಾಪಗ್ನಃ ವಿಷ್ಣುಃ ಅಪಿ ಸಕಲ ಜಗತಾಂ ಸಂತಾಪಂ ಸಹ ಹಂತಿ ಜಗತಿ ತಾಪಃ ನ ಭವೇತ್ ಪೀಡಾ ನ ಭವೇತ್ ಸಂತಾಪಃ ನ ಭವೇತ್ ಜಗತಃ ಸಂತಾಪಂ ನಾಶಯತಿ ಅತಃ ಮೇಘೋಪಿ ಸಂತಾಪಗ್ನಃ ವಿಷ್ಣುರಪಿ ಸಂತಾಪಗ್ನಃ ಸಂಶಯ ಅಸ್ತಿ ತ್ರಿಶಃ ಸಂತಾಪಗ್ನಂ ಸಕಲ ಜಗತಾಂ ಶಾರ್ಂಗಚಾಪಾಭಿರಾಮಂ ಕಾಲಮೇಘ ಅಸ್ತಿ ಚೇತ್ ತಸ್ಮಿನ್ ಕಾಲಮೇಘೆ ಕದಾಚಿತ್ ಇಂದ್ರಚಾಪಃ ದೃಶ್ಯತೆ ಇಂದ್ರಚಾಪಃ ज्ञातवन्तो वा मेघे एक धनुः दृश्यते अत्र किं धनुः इति चेत् शार्ङ्गचापाभिरामम् पूर्वमुक्तमस्ति किमिति विष्णोः चापस्य नाम धनुषः नाम शार्ङ्गम् शार्ङ्गरूपेण चापेन अयम् अतिसुन्दरः अस्ति अभिरामं सुन्दरम् इत्यर्थः शार्ङ्गचापेन अभिरामः अस्ति सः मेघः इन्द्रचापेन सुन्दरः अस्ति अयं श्रीमन्महाविष्णुः शार्ङ्गरूपेण चापेन अभिरामः अस्ति तं शार्ङ्गचापाभिरामं सुन्दरम् अभिरामं सुन्दरं मनोज्ञं लक्ष्मी विद्युल्लसितं महान् मेघः अस्ति चेत् मेघमध्ये कदाचित् विद्युल्लसितं भवति विद्युत् तडित् तडित् भवति किल कदाचिदेवं भवति आकाशं पश्यामश्चेत् मेघः अस्ति कृष्णवर्णमेघः अस्ति मध्ये विद्युत् लसति अस्मिन् श्रीमन्नारायणे विद्युत् का अस्ति इति चेत् लक्ष्मीः स्वयं विद्युत् लक्ष्मी एव अत्र तडित् रूपेण अस्ति लक्ष्मीरूप विद्युता लसितः लसितः अलङ्कृतः इत्यर्थः लक्ष्मी विद्युल्लसितम् अतः मेघेपि विद्युत् अस्ति विष्णौ अपि विद्युत् अस्ति विष्णौ विद्युत् का इति चेत् लक्ष्मी विद्युत् अस्ति लक्ष्मी विद्युता अलङ्कृतः अस्ति तादृशं तथैव अतसी गुच्छसच्छायकायम् अतसी इति कश्चन पुष्पविशेषः इति लिखन्ति अहं न दृष्टवान् कृष्णवर्णं पुष्पम् इति वदति कविः अतसी गुच्छम् इति अतसी पुष्पाणां गुच्छमस्ति तस्य उत्तमा छाया नाम अत्यन्तं कृष्णवर्णम् इत्यर्थः अतीव कृष्णवर्णानि कानिचित् पुष्पाणि तेषां समूहः अस्ति चेत् यथा कृष्णवर्णः मेघः दृश्यते नारायणोऽपि तादृशः अस्ति अतः अतसी गुच्छसच्छायकायः अस्ति गुच्छः समूहः तस्य सच्छायः नाम छाया नाम कान्तिः इत्यर्थः तादृशकान्त्या युक्तः अतसी गुच्छसच्छायकायम् किं तस्य नाम इति चेत् वैकुण्ठाख्यं वैकुण्ठनामकम् अनन्तरं मेघः सः अस्ति सः चातकानां शरण्यः एका अस्माकं कवीनां मध्ये एका कथा अस्ति कथा नाम किम् एतादृशवचनानि सन्ति किं तस्य एकः शब्दः अस्ति अहं विस्मृतवान् कविकल्पना केवलं चातकपक्षी इति पक्षी भवति सः चातकपक्षी केवलं मेघजलं पिबति अन्यज्जलमेव न पिबति इति कवयः कवीनां लोके प्रसिद्धिरस्ति तर्हि विश्वासः न करणीयः कवीनां लोके अस्ति एतदस्ति किल किं तत् हंसक्षीरन्यायः इति श्रुतवन्तो भवन्तः हंसाय क्षीरमपि अनन्तरम् एकस्मिन् पात्रे क्षीरं जलं च योजयित्वा यच्छन्ति चेत् हंसः किं करोति केवलं जलं स्वीकरोति क्षीरं तत्रैव त्यजति क्षीरमेव स्वीकरोति प्रयोगं मा कुर्वन्तु हंसः वृथा मृतः भवति एतस्य किं वद कविसमयः इत्युच्यते कवीनां लोके अस्ति कविसमयः अस्ति किमिति अत्र कविसमयः इति चेत् चातकाः सन्ति चातकानां शरण्यं चातकाः जलनिमित्तम् एतं मेघं शरणं गच्छन्ति अतः एषः मेघः चातकानां शरण्यः अस्ति इदानीं विष्णुः चेत् मुनिजनमनश्चातकानां शरण्यं मुनिजनानां मनांसि सन्ति किल तेषां निमित्तं किं जलम् आवश्यकं भगवता विष्णोः अनुग्रहः एव आवश्यकः अतः मुनिजनमनश्चातकाः ये सन्ति ते सर्वे तमेव शरणं गच्छन्ति अतः मुनिजनमनसां चातकः विष्णुः अस्ति
अतः मुनिजन मनश्चातकानां शरण्यं तादृशम्। अन्तिममस्ति कारुण्यापम्। आपः जलं, मेघे जलं भवति। विष्णौ जलं कीदृशम् इति चेत् कारुण्यमेव आपः। करुणा एव जलं, कारुण्यापः। तं कारुण्यापं कालमेघं ददर्श। सर्वत्र द्वितीया विभक्तिः अस्ति, ज्ञातव्यं। कालमेघं ददर्श। कीदृशं कालमेघम् इति चेत् सन्तापघ्नं, सकलजगतां सन्तापघ्नं, शार्ङ्गचापाभिरामं, लक्ष्मीविद्युल्लसितं, अतसीगुच्छसच्छायकायं, वैकुण्ठाख्यं, मुनिजनमनश्चातकानां शरण्यं, कारुण्यापं कालमेघं 13 परिषत् ददर्श इति अन्वयः। कालमेघं कृष्णवर्णं मेघं। कालशब्दस्य कृष्णः इत्यर्थः। कालः, कालमेघं कृष्णवर्णं मेघं। कारुण्यमेव जलं। विष्णौ जलमस्ति इत्युक्ते किं जलम् इति चेत् कारुण्यं, करुणा एव जलं। तादृशजलेन सह पूर्णः अस्ति। कारुण्यापं, कारुण्यरूपजलेन सहितं कारुण्यापं कालमेघं 13 परिषत् ददर्श, दृष्टवान् इत्यन्वयः। 13 परिषत् देवानां समूहः, 13 समूहः। अतसीगुच्छ तदेव उक्तवान् किल, एकः पुष्पविशेषः। अहं तद् पुष्पं न दृष्टवान्। कविः वदति कृष्णवर्णं पुष्पम् इति। अतीव कृष्णवर्णं पुष्पम् अतसी, तस्य गुच्छम् अस्ति, समूहः, तस्य कान्तियुक्तम्। अतसीगुच्छ सच्छायकायम्। इदानीं कृष्णवर्णानि पुष्पाणि सन्ति इति चिन्तयतु। ततः एका कान्तिः बहिरागच्छति। किं वक्तव्यं? पुष्पाणां कान्तिः बहिरागच्छति, तेजः किञ्चिदागच्छति किल, ततः प्रकाशः, तादृशं स्यात् इति चिन्तयतु। अतसीगुच्छ सच्छायकायं। विष्णोः शरीरं तादृशमस्ति, तादृशं दृष्टवन्तः देवाः। सो कालमेघं कृष्णवर्णं मेघं दृष्टवन्तः। मेघं दृष्टवन्तः। मेघो नाम कः इति चेत् भगवान् विष्णुरेव। अतः विष्णोः यानि विशेषणानि सन्ति तानि सर्वाणि मेघेपि सङ्गच्छन्ति। मेघस्य विशेषणानि विष्णौ अपि सङ्गच्छन्ति। विष्णुरूपं मेघं दृष्टवन्तः इति तात्पर्यम्। सत् छाया, छाया नाम कान्तिः इत्यर्थः। तद्युक्तं कायं शरीरं, सच्छायकायम्। चापः नाम धनुः। धनुषः नाम किं? शार्ङ्गं। शार्ङ्गनामकेन धनुषा अभिरामं सुन्दरं। विष्णुः शार्ङ्गं गृहीतवान् अस्ति, तस्य धनुषः नाम शार्ङ्गम् इति धनुः। तस्मात् कारणात् सः इतोपि सुन्दरः दृश्यते। शार्ङ्गचापेन अभिरामः अस्ति। तादृशं विष्णुं दृष्टवन्तः। देवाः सर्वे दृष्टवन्तः। ददर्श इति एकवचनमस्ति। किमर्थं? 13 परिषत् ददर्श। देवानां परिषत् एका एव। परिषदि सदस्याः बहवः सन्ति, परिषत् एका। महोदय पृच्छतु। 13 परिषत् तदेव देवानां समूहः। 13 देवाः, देवानां परिषत् समूहः ददर्श, अपश्यत्। प्रश्नः अस्ति वा? उक्त नैव एतदर्थमेव 13 इति शब्दाः देवानां विषये 13 इति शब्दः किमर्थमस्ति इति चेत् सामान्यतः मनुष्याणां 4 दशाः सन्ति। बाल्यं न वा, कौमारं, यौवनं, वार्धकम् इति 4 दशाः अस्माकं सर्वेषां भवति किल। मम शैशवं बाल्यं समाप्तं, यौवनं समाप्तम्, इदानीं वृद्धः जायमानः अस्मि। इदानीं 3 देवानां तु देवाः बालाः भवन्ति कदाचित्, अनन्तरं तु कौमारं भवति, यौवनं भवति। देवाः वृद्धाः कदापि न भवन्ति। देवाः वृद्धाः न भवन्ति, देवाः मृताः न भवन्ति। अमराः किल ते, मरणमपि नास्ति, वार्धकमपि नास्ति। अत एव अस्माकं देशे तावन्तः देवाः, 33 कोटिदेवाः।
अतः मया उक्तम् इति न, त्रिदशाः इति संस्कृतप्रकारतः स एव अर्थः। तिस्रः दशाः येषां ते त्रिदशाः। मुनिजनाः सन्ति किल, बहवः मुनयः, मुनीनां मनांसि एव चातकपक्षिणः। तस्य चातकपक्षिणः निमित्तं भगवतः विष्णोः करुणाजलमेव आवश्यकम्। अतः मुनिजनश्चातकानां शरण्यम्। अन्य प्रश्नः अस्ति वा? कालमेघं कृष्णवर्णं मेघम्। 13 देवानां समूहः। भगिनी एकं कर्तुं शक्यते अथवा? तर्हि पुनः एकं श्लोकं समापयामः। तर्हि इदानीम् अस्मिन् पद्ये किमुक्तम् अभवत्? गत्वा वैकुण्ठं गत्वा विष्णुं दृष्टवन्तः। दर्शनं न पर्याप्तं, प्रथमं स्तवनं करणीयम्। अतः किं स्तुतवन्तः? द्वित्राणि पद्यानि सन्ति, अत्र एकमेव पद्यं रक्षितमस्ति। नारायणाय नलिनाय तलोचनाय नामावशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेश नाभीपुटाय पुरुषाय नमः परस्मै। कुत्रापि सन्धिरेव नास्ति, पदविभागः कृतः एव अस्ति। परस्मै पुरुषाय नमः। श्रीमन्नारायणः परः पुरुषः, स परस्मै पुरुषाय, श्रेष्ठाय पुरुषाय, परमपुरुषः इति उच्यते किल, तस्मै पुरुषाय, परस्मै पुरुषाय नमः। कीदृशः सः परमपुरुषः इति चेत् तस्य विशेषणानि वदन्ति। परस्मै पुरुषाय नारायणाय नमः। सः नारायणः नलिनायतलोचनः। नलिनं नाम कमलमेव, कमलवत् आयतं लोचनं। कमलं नाम कमलपुष्पमिव लोचनानि एवमेवं भवन्ति इति न चिन्तनीयं, कमलदलम् इत्यर्थः। कमललोचनः इत्युक्ते कमलपुष्पं यथा अस्ति पूर्णः आकारः अस्माभिः न स्वीकरणीयः, कमलस्य दलम् अतीव विस्तृतं यथा अस्ति तथा। अतः नलिनायतलोचनः, आयतं विशालं, नलिनवत् आयतं विशालं लोचनं यस्य सः नलिनायतलोचनः। नलिनायतलोचनः, नलिनं कमलं, कमलं नाम कमलदलम् इति अर्थः स्वीकरणीयः। कमलदलवत् आयतं विशालं लोचने यस्य सः, विशाले लोचने यस्य सः नलिनायतलोचनः। आयतं विशालम् आयतम्। अतः नलिनायतलोचनाय नारायणाय नमः इति एकं वाक्यम्। अग्रे पुनः नामावशेषितमहाबलिवैभवाय। सः एकं मुख्यं कार्यं कृतवान्। किमिति चेत् इदानीं रावणस्य पीडा अस्ति, ततोपि पूर्वं का पीडा आसीत् इति चेत् बलिचक्रवर्ती इति कश्चन आसीत्। सः लोके सर्वत्र पीडां ददाति स्म, राक्षसः। अतः सर्वेपि देवाः गत्वा किं कृतवन्तः? भगवन्तं विष्णुं प्रार्थितवन्तः। सः बलिचक्रवर्ती किं करोति स्म? सर्वेभ्यः दानं ददाति स्म। एषः वामनावतारेण तत्र गतवान्। तत्र गत्वा तमुद्दिश्य भूमिं पृष्टवान्। कथां जानन्ति भवन्तः। तृतीयं पादं कुत्र स्थापयामि इति यदा पृष्टवान् बलिचक्रवर्ती, मम शिरसि स्थापयतु इति शिरः दर्शितवान्। अतः एष तस्य शिरसि पादं स्थापितवान् त्रिविक्रमावतारं धृत्वा। सः तं पातालं प्रति प्रेषितवान्। तावत्पर्यन्तं लोके सर्वत्र महाबलिचक्रवर्तिनः वैभवं सर्वेपि वदन्ति स्म। महाबलिः एवं करोति तथा एतद् सर्वं। किन्तु विष्णुः यदा एवं कृतवान् तदनन्तरं तस्य केवलं नामावशेषितम् अभवत्। नाम केवलं श्रूयते। बलिचक्रवर्ती इति कश्चित् नाम अस्ति, तावदेव एकः आसीत् इति नाम श्रूयते। बलिचक्रवर्तिनः वैभवम् इदानीं तु नास्त्येव। येन बलिचक्रवर्तिनः नामावशेषः कृतः अस्ति सः नामावशेषितमहाबलिवैभवाय नारायणाय नमः।
प्रथमं नारायणाय नमः कीदृशाय नलिनायतलोचनाय नारायणाय नमः अनन्तरं नामावशेषितमहाबलिवैभवाय नारायणाय नमः पुनः एकं दीर्घं शब्दं वदति नानाचराचरविधायकजन्मदेशनाभीपुटाय शब्दः दीर्घः अस्ति अर्थः अतीव सरलः अस्ति अस्य शब्दस्य अर्थः ब्रह्मणः उत्पत्तिस्थानाय इत्यर्थः नानाचराचरविधायकजन्मदेशः नानाचराचराणां जन्म कुत्र भवति इति कः विधानं करोति ब्रह्मा करोति मम जन्म कुत्र भवेत् इति निर्णयं कः करोति ब्रह्मा करोति अतः नानाचराचराणां विधायकं यदस्ति तस्य जन्मदेशः नानाचराचरविधायकशब्दस्य ब्रह्मा इति केवलम् अर्थं गृह्णन्तु नानाचराचरविधायक नाम ब्रह्मा ब्रह्मणः जन्मदेशः ब्रह्मणः जन्मदेशः कुत्र इति चेत् विष्णोः नाभीपुटं नाभीपुटं नाम नाभिकमलम् इत्यर्थः नाभि यदस्ति नाभीपुटम् एव तदेव तस्य जन्मस्थानं यस्य नाभिः ब्रह्मणः जन्मस्थानम् अस्ति तस्मै नारायणाय नमः अतः कर्तृपदं नाम कर्तृपदं न नारायणाय नमः इति क्रिया अस्ति अत्र कस्मै नमः इति चेत् नारायणाय नमः कीदृशाय नारायणाय नलिनायतलोचनाय नामावशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेशनाभीपुटाय परस्मै पुरुषाय नारायणाय नमः अत्र एषः शब्दः नानाचराचरविधायकजन्मदेशनाभीपुटाय दीर्घः शब्दः अस्ति अर्थं तावदेव गृह्णन्तु ब्रह्मणः उत्पत्तिस्थानं यस्य नाभिकमलम् अस्ति तस्मै नारायणाय नमः इत्यर्थः सर्वे शब्दाः ज्ञाताः इदं पद्यं यत्र कुत्रापि कदाचित् भगवन्तं विष्णुमुद्दिश्य मन्दिरं गच्छामः वक्तुं योग्यम् इदं पद्यम् अवश्यं कण्ठस्थं कुर्वन्तु इदं पद्यं नारायणाय नलिनाय तलोचनाय वदन्तु नामावशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेश नाभीपुटाय पुरुषाय नमः परस्मै एवं स्तुतिं कृतवन्तः अनन्तरं किं भवति इति श्वः द्रक्ष्यामः।